वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। अहं प्रोफेसर किशोर चंद्र पाढ़ी। इदं त्रयोदश पत्रं ग्रंथस्य नाम भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखर ग्रंथस्य कारक प्रकरणस्य सूत्रद्वयम् आधृत्य अद्य चर्चा प्रचलति। प्रथमं सूत्रं भवति यस्य च भावेन भावलक्षणं। द्वितीयं सूत्रं भवति यतश्च निर्धारणम्। पाठस्य मुख्यांशः एवं भवन्ति। सूत्रस्य उदाहरणानि, सूत्रस्य प्रवृतौ बीजं, राहु परागे स्नायात् इत्यत्र सति सप्तम्याः अभावः, यतश्च निर्धारणम् इति सूत्रस्य अर्थः, उदाहरणानि, यतः पदोपदेशस्य प्रयोजनं, निर्धारणं विभक्त्यर्थः। प्रथमतः यस्य च भावेन भावलक्षणम् इति सूत्रस्य चर्चा क्रियते। आदौ उपक्रमः। विधिसूत्रमिदं अनेन सूत्रेण सप्तमी विभक्तिः विधीयते। उपपदविभक्तिसूत्रं यया क्रियया क्रियान्तरस्य बोध भवति सा लक्षणक्रिया, सा ज्ञापकक्रिया वा कथ्यते। यस्याः क्रियायाः बोध भवति सा ज्ञाप्यक्रिया भवति। क्रिया द्विविधा भवति, यथा कर्तृनिष्ठा क्रिया, कर्मनिष्ठा च क्रिया। लक्षण क्रिया प्रायः कृत् प्रत्ययेन सूचिता वर्तते। प्रसिद्ध क्रियाश्रययोः कर्तृकर्मणोः वाचकात् शब्दात् लक्ष्य लक्षण भाव संबंधे षष्ठी प्राप्ता। ताम षष्ठीं प्रवाद्य यस्य च भावेन भावलक्षणमिति सूत्रेण सप्तमी विधीयते। प्रकृतस्थले क्रियाणां परस्परं बुद्ध्यबोधक भावः, लक्ष्य लक्षण भावः, ज्ञाप्य ज्ञापक भावः संबंधः सिद्धः। यत्र गोधन क्रियायाः सत्ता आसीत् तत्र गमन क्रियायाः सत्ता फलिता भवति। अतः सति सप्तमी इति उच्यते। कूत्रचित् क्रियायाः साक्षात् प्रयोग न प्राप्यते अपितु सत्याम् इत्यादि शब्दस्य प्रयोग दृश्यते। अतः भावसप्तमी सति सप्तमी अपि कथ्यते। अर्थात् यस्य च भावेन भावलक्षणम् इति सूत्रेण या सप्तमी विहिता सा सप्तमी सति सप्तमी इति उच्यते, अथवा भावसप्तमी इति कथ्यते। अधुना सूत्रार्थः विविच्यते। भावस्य क्रियायाः भावस्य लक्षणं भावलक्षणं यस्य षष्ट्यन्तं पदं च इति अव्ययपदं। भावे न तृतीयान्तं भावलक्षणं प्रथमान्तं। सप्तम्यधिकरेण करणे च इति सूत्रात् सप्तमीति पदम् अनुवर्तते। अत्र सूत्रे भावशब्दस्य अर्थः क्रिया। निर्ज्ञातकाला हि क्रिया उच्यते। अनिर्ज्ञातकालायाः क्रियायाः कालपरिच्छेदकत्वात् लक्षणम्। क्रियाश्रय भवति कर्ता कर्म च।
अतएव कौंडभट्टेन भूषणसारे उक्तम फले प्रधानम व्यापारः तिंगर्थस्तु विशेषणम्। फल व्यापार युह धातु आश्रयेतु तिंगः स्मृता, अर्थात क्रियाश्रय भवति कर्ता कर्मच। व्यापार रूप क्रियाश्रय कर्ता, फल रूप क्रियाश्रय कर्म। इह लक्षणत्वं साक्षात् क्रियाया। आश्रयस्य ब्राह्मणादेस्तु क्रियाद्वारेण इति ज्ञातव्यं, तथा च यस्य क्रियया क्रियान्तरं लक्ष्यते ततः ज्ञापक क्रियाश्रयवाचकात् सप्तमी स्यात् इति सूत्रार्थः निष्पन्नः। अधुना सूत्रस्य उदाहरणं प्रस्तूयते। अत्र कर्तरी उदाहरणं भवति ब्राह्मणेषु अधियानेषु गतः इति। गुरुः कदा गतः इति प्रश्ने, इति आकांक्षायां ब्राह्मणेषु अधियानेषु गतः इति उत्तरम् आयात्। अनेन वाक्येन छात्रस्य अध्ययन क्रियया गुरोः गमन क्रियायाः बोध भवति। अतः ज्ञापक क्रियाश्रयवाचकयोः ब्राह्मण अधियान पदयोः उभयोः सप्तमी सिद्धा भवति। ज्ञापिका क्रिया अध्ययन क्रिया, अत्र क्रियाश्रयः छात्ररूपः कर्ता। तदनन्तरं कर्मणः उदाहरणं भवति गोसु दुह्यमानाशु गतः इति। अत्र गमनक्रियायाः ज्ञापिका क्रिया भवति दोहनक्रिया। तस्याः आश्रयः गोरूपं कर्म, ज्ञापक क्रियाश्रयवाचकात् सप्तमीति नियमेन गोपद दुह्यमान पदयोः उभयोः सप्तमी सिद्धा भवति। काचित् क्रिया स्व आधारकालेन अन्यां क्रियां परिच्छिन्नति, यथा गोसु दुह्यमानासुगतः इति। काचित् क्रिया स्व आधारकाल अव्यवहित पूर्वकालेन अन्यां क्रियां परिच्छिन्नति, यथा गोसु दुह्यमानासु गमिष्यति। अर्थात् यदा गोदहनस्य प्रारंभो भविष्यति तदा गमिष्यति। काचित् क्रिया स्व आधारकाल अनन्तरकालेन अन्यां क्रियां परिच्छिन्नति, यथा गोसु दुग्धासु गतः इति। अर्थात् गोदोहन क्रियायाः निष्पत्ति अनन्तरं गतः इति। अस्य सूत्रस्य प्रवृत्तौ बीजं निरूप्यते। अत्र ज्ञापकत्वं सप्तम्यर्थः। भावलक्षणम् इति उक्तेः क्रियायामेव अन्वयो भवति। लक्षलक्षणभावः शब्दबोध्ये एव एतत् सूत्रस्य प्रवृत्तौ बीजं भवति। किन्तु तस्य भूयो दर्शनादि रूपं मानान्तरेण ग्रहणापेक्षा न भवति। अतः शब्दोच्चारणं विना मानान्तरेण प्रमाणान्तरेण ज्ञाप्य ज्ञापक भाव सिद्धेपि यस्य च भावेन भावलक्षणं इति सूत्रस्य प्रवृत्तेर् न भवति। अन्यथा उदिते आदित्ये तमो नष्टम्
इत्यादौ एव सप्तमी स्यात् एवं च गोषु दुह्यमानासु गतः इत्यत्र सप्तमी न भविष्यति। उदिते आदित्ये तमोनष्टम् इत्यत्र सूर्योदयो तमोनाशयोः ज्ञाप्य ज्ञापक भाव संबंधो वर्तते। सूर्योदयः ज्ञापकः तमोनाशः ज्ञाप्यः प्रकृत ज्ञाप्य ज्ञापक भाव संबंधस्य प्रत्यक्षेन प्रतिदिनं बोध भवति। अतः शब्दमात्र बोध्यतायाः अभावो वर्तते। शब्द द्वारा अज्ञात ज्ञाप्य ज्ञापक भाव संबंधस्य बोधे सति सप्तमी भवति। देवदत्तः प्रतिदिनं गच्छति, कदाचित् गोदहनात् पूर्वं, कदाचित् गोदहनसमये, कदाचित् गोदहनात् परम्। एवं च देवदत्तस्य गमनसमयो नन्योतो वर्तते। यथा सूर्योदयः नियतः तथैव देवदत्तस्य गमनसमयः नियतः न नियमितः वर्तते। अतः देवदत्तः कदागतः इति आकांक्षायाम्, इति प्रश्ने, इति जिज्ञासायाम् गोसु दुह्यमानासुगतः इत्यादि वाक्य द्वारा अज्ञात ज्ञाप्य ज्ञापक संबंधस्य बोध भवति। एवं च तत्रैव सति सप्तम्याः विधानं भवति। नावश्यं तदेव लक्षणं भवति, येन पुनः पुनः लक्ष्यते। सकृदपि जन्निमितत्वाय कल्पते, तदपि लक्षणं भवति इति भाष्ये उक्तं। यत्र प्रमाणान्तरेण ज्ञातस्वरूपार्थस्य काल विशेषादि ज्ञापनार्थं शब्द प्रयोगः तत्रैव सूत्रमिदं प्रवर्तते। यस्य च भावेन भावलक्षणं इति सूत्रं अन्यत्र न प्रवर्तते। केवलं प्रमाणान्तरेण ज्ञातस्वरूपार्थस्य कालादि विशेषादि ज्ञापनार्थं शब्द प्रयोगः भवति, त्रैव इदं सूत्रं प्रवर्तते। राहु परागे स्नायात् इत्यत्र कथं न सति सप्तमी इति शंका आयाति। धर्मशास्त्रे नियमो वर्तते, राहु परागे स्नायात् इति। अत्र वाक्ये राहु पराग क्रियया स्नान क्रियायाः बोधो भवति। अतः लक्ष्य लक्षण भाव बोधिका सति सप्तमी कथम न स्वीक्रियते इति शंका आयाति। अत्र समाधानं क्रियते। वस्तुतः राहु परागे स्नायात् इति वाक्ये लक्ष्य लक्षण भावः संबंधः अथवा ज्ञाप्य ज्ञापक भाव संबंधः न स्वीकृतः, किंतु निमित्त निमित्ति भाव संबंधः स्वीकरणीयः। अत्र राहु परागः निमित्तः, स्नान क्रिया निमित्ति भूता, एवं च राहु परागस्य अनन्तरं स्नानं करणीयम् इति वाक्यस्य अर्थः। अतः अत्र यस्य च भावेन भावलक्षणम् इति सूत्रेण सति सप्तमी न भवति। अत्र राहु पराग पदेन तदाश्रयकालः उच्यते। अतः आधारोधिकरणम् इति सूत्रेण अधिकरणसंज्ञा भवति।
अतः सप्तम्यधिकरणे चैति सूत्रेण सप्तमी विहिता। एवं च विवाहे नंदी मुखम कुर्यात् इति वाक्यम वर्तते धर्मशास्त्रे। अस्मिन् वाक्ये विवाह पदेन तत् प्राक्कालः उच्यते, अर्थात विवाहस्य प्राक्काले नंदी मुख श्राद्धं कुर्यात् इति। अत्रात् विवाह कालः लक्ष्यको भवति न तु क्रिया, अतः अधिकरण सप्तमी भवति न तु सति सप्तमी। इत्थं यस्य च भावेन भावलक्षणम् इति सूत्रम् आलोचितम्। यदि लक्ष्य लक्षण भावः कल्पितः बुध्यते वा तत्र सति सप्तमी भवति, किंतु अनादरे आधिक्य गम्यमाने षष्ठी सप्तमी च उभयम् अपि भवति। एतदर्थं पाणिनिना षष्ठी चानादरे इति सूत्रं प्रणीतं। एवं च उदाहरणं प्रदत्तं रुदति रुदतः प्राव्राजित् इति। तदनन्तरं अत्र सूत्रे एकं वार्तिकं पठितं सिद्धान्तकौमुद्याम्। अर्हाणां कर्तृत्वे अनर्हाणां अकर्तृत्वे तद्वैपरीत्ये च इति अस्य आशयः प्रदर्श्यते। यां क्रियां प्रति यो योग्यः स तां क्रियां प्रति अरह भवति, यः अयोग्यो भवति स अनर्हो भवति। अस्य वार्तिकस्य चत्वारि वाक्यानि सन्ति। अरहाणां कर्तृत्वे इति एकं वाक्यम्, अनर्हाणां अकर्तृत्वे इति द्वितीयं वाक्यम्, अरहाणां अकर्तृत्वे इति तृतीयं वाक्यम्, अनर्हाणां कर्तृत्वे इति चतुर्थं वाक्यम्। प्रथमवाक्यस्य अर्थो भवति यस्यां क्रियायां ये उचितः ते अरः भवन्ति, तेषां कर्तृत्वे विवक्षिते सति तत्र सप्तमी स्यात् इति वार्तिकार्थः। उदाहरणं यथा सत्सु तरत्सु अशन्तः आसते इति। अत्र तरणक्रियां प्रति योग्यः सत्पुरुषः न तु असत्पुरुषः, अतः तरणक्रियां प्रति सत् भवति अरः, अतः सतः कर्तृत्वे विवक्षिते अनेन वार्तिकेन अरः कर्तरि सप्तमी विधीयते। अतः सत्सु तरस्सु असन्तः आसते इति वाक्यं सुपपन्नम्। द्वितीय वाक्यस्य अर्थः भवति यस्यां क्रियायां येषां कर्तृत्वम् अनुचितं तेषां अकर्तृत्वे विवक्षिते च सप्तमी स्यात् इति अर्थः। उदाहरणं यथा असत्सु तिष्ठसु शन्तः तरन्ति इति। अत्र वाक्ये तरणक्रिया निरूपितः अरः कर्ता अनरः कर्ता च विद्येते, तत्र अनरहे कर्तरि सप्तमी विधीयते, अतः असत्सु तिष्ठसु इत्यत्र सप्तमी विहिता। तृतीय वाक्यस्य अर्थो भवति येषां कर्तृत्वम् उचितम् तेषां अकर्तृत्वे विवक्षिते च सप्तमी स्यात्। एतद् वाक्यं
प्रथम वाक्यस्य विपरीतं भवति। उदाहरणं यथा सस्यु तिष्ठस्यु संतक तरन्ति, अत्र तरण क्रियायां अरहस्य कर्तृत्व अविवक्षायां अरह कर्तृवाचक प्रातिपदिकात् सत्सु तिष्ठस्यु इत्यत्र सप्तमी सिद्धा। चतुर्थ वाक्यस्य अर्थः येषां च कर्तृत्वं नोचितं तेषां कर्तृत्वे च सप्तमी स्यात् इति, एतत् द्वितीय वाक्यस्य विपरीतं भवति। उदाहरणं यथा असच्छु तरस्सु शन्तक तिष्ठन्ति इति, अत्र अनर्हस्य कर्तृत्व विवक्षायां अनर्ह कर्तृबोधक प्रातिपदिकात् अशंशब्दात् सप्तमी भवति। सत्रि प्रत्ययस्य विधान संगतिः प्रदर्श्यते। कर्तृबोधक अकर्तृबोधक सप्तम्यंत पद उपस्थाप्य अर्थस्य क्रियया साकं समानाधिकरण्य संबंधेन अन्वयो भवति। अर्थात अप्रथमार्थे क्रियायाः समानाधिकरण्य संबंधेन अन्वयात् लटः सत्रुशान चौ अप्रथमा समानाधिकरणे इति सूत्रेण लटः स्थाने सत्रिशानचोः विधानं भवति। अत्र सत्रि प्रत्यय विधानं सस्सु तरस्सु असस्सु तिष्ठस्सु इत्यादयः प्रयोगाः भवन्ति। प्रकृतवार्तिकेन लक्ष लक्षण भावस्य गम्यमाना भावेपि सति सप्तमी विधीयते। इत्थं वार्तिकमपि चर्चितं। ततः यतश्च निर्धारणम् इति सूत्रम् आलोच्यते। आदौ उपक्रमः विधिसूत्रमिदं उपपदविभक्तिसूत्रम् उपपदविभक्त्या सम्बन्धसामान्यम् अवगम्यते। विशेषावगमस्तु प्रकरणादिपर्यालोचनया लभ्यते। अनेन सूत्रेण षष्टिसप्तम्यौ विधीयेते। शब्दाः चतुर्विधाः भवन्ति। महाभाष्ये पतञ्जलिना उक्तम् चतुष्टयि शब्दानां प्रवृत्तिर्भवति इति। तद्यथा जातिवाचकः गुणवाचकः क्रियावाचकः जदृच्छावाचकः अर्थात् संज्ञावाचकः सत्ता ब्राह्मण क्षत्रिय वैश्य शूद्र प्रभृतयः जातिवाचकः शब्दाः भवन्ति। शुक्ल कृष्ण नील रक्तादयः गुणवाचकः भवन्ति। पाचक पाठकादयः क्रियावाचकः। टी घू भ डिथ प्रभृतयः संज्ञावाचकः शब्दाः सन्ति। अधुना सूत्रार्थः विविच्यते। यतः इति अव्ययं पदम्, च इति अव्ययं पदम्, निर्धारणं प्रथमान्तं पदम्, सप्तम्यधिकरणे च इति सूत्रात् सप्तमी पदम् अनुवर्तते। षष्ठी चानादरे इति सूत्रात् षष्ठी पदम् अनुवर्तते। अत्र यतः इत्यस्य समुदायार्थः यत् ततोः नित्यसम्बन्धत्वात् तत इत्यस्य अध्याहारो भवति। अतः यतः पृथक्करणं तद्वाचकात् षष्टिसप्तम्यौ स्तः इति सूत्रार्थः। निर्धारणं पृथक्करणम् अनेकतः
एकस्य पृथक्करणं भवति तेन समुदायः इति लभ्यते। यतः इति शब्दस्य अर्थः भवति समुदायात्। अतः जाति गुण क्रिया संज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं। यतः पृथक्करणं तद्वाचकात् प्रातिपदिकात् षष्टि सप्तम्यौ स्तः इति सूत्रार्थः प्रतिपादितः दीक्षितेन। नागेशमते विशिष्टपदस्य अध्याहारो भवति तेन जात्यादि विशिष्टस्य श्वेतरव्यावृतधर्मत्व प्रकारक ज्ञान विषयीकरणं निर्धारणम् इत्यर्थ संगच्छति। एवं च जदव्यावृतधर्मवत्त्वं जात्यादि विशिष्टस्य प्रतिपाद्यते ततः षष्टि सप्तम्यौस्त यश्च निर्धार्यते अर्थात पृथक क्रियते जस्मात् निर्धार्यते येन रूपेण निर्धार्यते इति त्रयाणाम् उपादाने एव यतश्च निर्धारणम् इति सूत्रं प्रवर्तते। अस्य सूत्रस्य उदाहरणानि प्रस्तुयन्ते। आदौ जातिवाचकस्य उदाहरणं नृणां नृषि वा ब्राह्मणः श्रेष्ठः नृसमुदायस्य एकत्वेपि उद्भूत अवयवभेद विवक्षया नृणाम् इत्यत्र बहुवचनं निर्धारण विषये तिरोहित अवयवभेद विवक्षायां एकवचनं न भवति। ब्राह्मणत्वादि विशिष्टस्य तदीतर नरादि व्यावृत श्रेष्ठत्व धर्मवत्तया प्रतिपत्तिर भवति। अतः नृशब्दात् षष्टि सप्तमी विभक्तौ स्तः। परंतु नरेभ्यो राक्षसः क्रूरतमः इत्यत्र पंचमी भवति न तु सप्तमी। पंचमी विभक्ते इति सूत्रेण बाधात् षष्टिं बाधित्वा सप्तमीं च बाधित्वा पंचमी भवति। गुणवाचकस्य उदाहरणं भवति गवां गोषु वा कृष्णा बहुक्षीरा इति। अत्र गोसमुदायस्य एकदेशः कृष्णा गौः। अत्र बहुक्षीरतारूपगुणविशिष्टासु गोषु कृष्णयाः पृथक्करणं जातम्। अतः गोशब्दात् षष्टि सप्तम्यौ विधीयते। अतेव गवां कृष्णा बहुक्षीरा गोषु कृष्णा बहुक्षीरा इति वाक्यद्वयं सम्पन्नम्। क्रियावाचकस्य उदाहरणं भवति गच्छतां गच्छत्सु वा धावन् शीघ्र। अत्र गच्छत् क्रिया समुदायात् शीघ्रताम् आधृत्य धावन् इत्यस्य पृथक्करणं भवति। अतः सनन्तात् गच्छन् शब्दात् अनेन सूत्रेण षष्टि सप्तम्यौ स्तः। गच्छतां धावन् शीघ्र गच्छस्व धावन् शीघ्र इति वाक्यद्वयं साधु। संज्ञावाचकस्य उदाहरणं भवति छात्राणां छात्रेषु वा मैत्रः पटुः। छात्रसमुदायात् मैत्रसंज्ञकः छात्रः चतुरः इति वाक्यार्थः। अतः छात्र शब्दात् यतश्च निर्धारणम् इति सूत्रेण षष्ठी सप्तमी च विधीयते।
अतएव छात्राणां मैत्रः पटुः छात्रेषु मैत्रः पटुः इति वाक्यद्वयं भवति। सूत्रे यतः पद उपदेशस्य प्रयोजनं समुपस्थाप्यते। यतश्च निर्धारणम् इति सूत्रे यतः इति पदम् उपदिष्टम्। यतः इति पदस्य अभावे यस्य जाति विशिष्टस्य इति अर्थस्य लाभः स्यात्। एवं च नराणां क्षत्रियः शूरः इत्यादौ क्षत्रियपदात् एव षष्ठी स्यात्। यतः पृथक्करण धर्म विशिष्ट बोधकात् प्रातिपदिकात् षष्ठी सप्तमी च भविष्यतः। यतः समुदायात् पृथक्करणम् तत् समुदाय बोधकात् षष्ठी सप्तमी विधानाय सूत्रे यतः इति पदम् उपात्तम्। यतः इति पदाभावेपि क्षत्रियादि पदात् प्रथमा स्यात् इति शंका याति। अर्थात् सूत्रे यतः इति पदौपादानं नावश्यकम्। पृथक्करण धर्म विशिष्टवाचकात् प्रातिपदिकात् क्षत्रियादि शब्दात् प्रथमा प्राप्नोति। एवं च प्रथमायाः परत्वात् षष्ठ्याः सप्तम्यश्च स्वतः बाधः संभवति इति शंका। अत्र समाधानं क्रियते यतश्च निर्धारणम् इति सूत्रं यथा षष्ठ्याः अपवादभूतं तथैव प्रथमायाः अपि अपवादभूतम्। अतः अपवादत्वात् प्रथमा विभक्तिं बाधते। अतः जतः पद उपादानं नितराम् आवश्यकम्। अधुना निर्धारण विभक्त्यर्थः निरूप्यते। अवयव घटित समुदाय अवधिकम् अवयवेतर समुदायावृत्ति धर्म करणकम् पृथक्करणं निर्धारणं भवति। निर्धारण विषयत्व रूपः अवयव अवयवी भाव रूपश्च संबंधः निर्धारण षष्ठ्याः अर्थः। नृ समुदाय अवयवो द्विजः श्रेष्ठः इति बोधः। निर्धारणस्य करण उपस्थितत्वात् श्रेष्ठत्वादि धर्म रूपम् एव स्वीक्रियते। निर्धारणस्य विभक्त्यर्थत्वातेव न निर्धारणे इति सूत्रेण समासस्य निषेधः संगतः स्यात्। अर्थात् यत्र निर्धारणे अर्थे षष्ठी विभक्तिः विधीयते अथवा सप्तमी विभक्तिः विधीयते तत्र न निर्धारणे इति सूत्रेण समासस्य निषेधो भवति। नृणां नृषुवा द्विजः श्रेष्ठः इत्यत्र नृशब्दात् एकवचनं स्यात् इति शंका। नृणां नृषुवा द्विजः श्रेष्ठः इति वाक्ये नृसमुदायः एको वर्तते। अतः एकत्व विवक्षायां एकवचनं स्यात् इति शंका आयाति। अर्थात् नृणां नृषु इति बहुवचनस्य स्थाने एकवचनस्य प्रयोगः कर्तव्यः। यतो हि नृसमुदायः एकः। अत्र समाधानं क्रियते समुदाये अनेकाः व्यक्तयः सन्ति। अतेव समुदायवन्तर्गत प्रतिव्यक्तेः उद्भूत अवयव भेद विवक्षा स्वीकारात् बहुवचनं भवति। निर्धारण षष्ठी विषये जाति विवक्षाश्रयणं न भवति। कारके सूत्रे निर्धारणे कारकेषु
इति ब्रुयात इति भाष्योक्ति अत्रार्थि प्रमाणम भवति। मिदुचन्त्यात् पर इति सूत्रे अचह इति कथम एकवचनम इति शंका, अर्थात यदि निर्धारण स्थले सर्वत्र षष्ठी बहुवचनस्य विधानं भवेत् तदा मिदोचन्त्यात् परः इति सूत्र घटके अचः इति पदे निर्धारणे षष्ठी विभक्तौ कथम एकवचनम् इति शंका उदेति। मिदोचन्त्यात् परः इति सूत्रे अचः इति षष्ट्यन्तं पदं वर्तते। तत्र कस्मिन् अर्थे षष्ठीति जिज्ञासायां व्याख्याकारैः उक्तं निर्धारणे षष्ठी, अचः इति निर्धारणे षष्ठी। यदि निर्धारणे षष्ठी तर्हि बहुवचनं स्यात् अचामिति, कथम् एकवचननिर्देशः इति शङ्का। अत्र समाधानम् उपस्थाप्यते, वस्तुतः सर्वत्र निर्धारणे बहुवचनं भवति, परन्तु मिदोचन्त्यात् परः इति सूत्रे अचः इत्यत्र श्रौत्रत्वात् एकवचनं विहितं, छन्दवतो सूत्राणि भवन्ति। एवं च समासानां समूहमध्ये इति विग्रहे अचितादेशकालात् ठञ् इति सूत्रेण ठञ् प्रत्यये समासीकरूपं निष्पन्नम्। एवं च द्वन्द्वः समासिकस्य च इति सूत्रे एकवचनं निर्दिष्टम्। अत्र समूहार्थे ठक् प्रत्ययः, परन्तु समासानाम् इत्यत्र बहुवचनम् एव। इत्थं यतश्च निर्धारणम् इति सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। अत्र व्याख्यान प्रसंगे यस्य च भावेन भावलक्षणम् एवं च यतश्च निर्धारणम् इति सूत्रद्वयं व्याख्यातम्। तस्य व्याख्यानस्य मुख्यांशः उपस्थाप्यते। यस्य च भावेन भावलक्षणम् इति सूत्रेण सप्तमी विभक्तिः विधीयते। अत्र सूत्रे भावशब्दस्य अर्थः क्रिया। अनेन सूत्रेण या सप्तमी भवति सा सति सप्तमी भावसप्तमी वा इति कथ्यते। लक्ष्य लक्षण भाव संबंधे षष्ठी प्राप्ता, ताम षष्ठीं बाधित्वा अनेन सूत्रेण सप्तमी विहिता। ज्ञापक क्रियावाचकात् पदात् सप्तमी भवति। लक्ष्य लक्षण भावः शब्दबोध्य एव अस्य सूत्रस्य प्रवृतौ निमित्तम्। राहु परागे स्नायात् इत्यत्र अधिकरणे सप्तमी विहिता, न तु सति सप्तमी। लक्ष्य लक्षण भावस्य गम्यमाना भावेपि सति सप्तमी विधानाय अरहाणां कर्तृत्वे अनहराणां अकर्तृत्वे तद् वैपरीत्ये च इति वार्तिकं पठितम्। यतश्च निर्धारणम् इति सूत्रेण षष्ठी सप्तमी विभक्तौ विधीयेते, चतुष्टयी शब्दानां प्रवृत्तिर्भवति। जाति गुण क्रिया संज्ञाभिः समुदायात् एकदेशस्य पृथक्करणम् निर्धारणम्। यतः पृथक्करणम् तदवाचकात् प्रातिपदिकात् षष्ठी सप्तम्यौ स्तः, निर्धारण विषये सर्वत्र बहुवचनम् स्यात् इति सम्।